प्रयत्नं दद्विष्णाद्य परमं वदकं सदा वस्यन्ते सूरयाः दिवि वसक्षराज दद्विप्रासो विपन्यपोजाग्रवाकं दशमिन्दते विष्णाद्य परमं वदकं पर्याप्त्य अनन्तराजाय सर्वस्तोमोतिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदेप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नतयेतिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्नं दद्विष्णाद्य परमं वदकं सदा वस्यन्ते सूरयाः दिवि वसक्षराज दद्विप्रासो विपन्यपोजाग्रवाकं दशमिन्दते